अथैकोनत्रिंशोऽध्यायः। प्राचीनबर्हिरुवाच भगवंस्ते वचोऽस्माभिर्न सम्यगवगम्यते कवयस्तद्विजानन्ति न वयं कर्म मोहिताः। नारद उवाच पुरुषं पुरञ्जनं विद्याद्यद्व्यनक्त्यात्मनः पुरम् एकदवित्रिचतुष्पादं बहुपादमपादकं यो विज्ञाता हृतस्तस्य पुरुषस्य सखेश्वरः। यन्न विज्ञायते पुंभिर्नामभिर्वा क्रियागुणैः यदा जिघृक्षन् पुरुषः कार्त्स्न्येन प्रकृतिर्गुणान् नवद्वारं द्विहस्ताङ्घ्रिं तत्रामनुतसाध्विति। बुद्धिं तु प्रमदां विद्यान् ममाहमिति यत्कृतं यामधिष्ठाय देहेऽस्मिन् पुमान् भुङ्क्ते क्षभिर्गुणान्। सखाय इन्द्रियगणाज्ञानं कर्म च यत्कृतं सख्यस्तद्वृत्तयः प्राणः पञ्चवृत्तिर्यथोरगः। बृहद्बलं मनोविद्यादुभयेन्द्रियनायकं पञ्चालाः पञ्चविषया यन्मध्ये नवखं पुरम् अक्षिणीनासिके कर्णौ मुखं शिश्नगुदाविति द्वे द्वे द्वारौ बहिर्याति यस्तदिन्द्रियसंयुतः। अक्षिणीनासिके आस्यमिति पञ्चपुरः कृताः दक्षिणा दक्षिणः कर्ण उत्तरा चोत्तरः स्मृतः। पश्चिमे इत्यधो द्वारौ गुदं शिश्नमिहोच्यते खद्योताविर्मुखी चात्र नेत्रे एकत्र निर्मिते रूपं विभ्राजितं ताभ्यां विचष्टे चक्षुषेश्वरः। नलिनीनालिनीनासे गन्धः सौरभ उच्यते घ्राणो वधूतो मुख्यास्यं विपणो वाग्रसविद्रसः। आपणो व्यवहारोऽत्र चित्रमन्धो बहूदनं पितृहुर्दक्षिणः कर्ण उत्तरो देवहु स्मृतः। प्रवृत्तं च निवृत्तं च शास्त्रं पञ्चालसंज्ञितं पितृयानं देवयानं श्रोत्राच्छ्रुतधराद् व्रजेत्। आसुरी मेढ्रमर्वाग्द्वार्व्यवायो ग्रामीणां रतिः उपस्थो दुर्मदः प्रोक्तो निर्वृतिर्गुद उच्यते। वैशसं नरकम्पायुर्लुब्धकोन्धौ तु मे शृणु हस्तपादौ पुमांस्ताभ्यां युक्तो याति करोति च अन्तःपुरं च हृदयं विषुचिर्मन उच्यते। तत्र मोहं प्रसादं वा हर्षं प्राप्नोति तद्गुणैः यथा यथा विक्रियते गुणाक्तो विकरोति वा तथा तथोपद्रष्टात्मा तद्वृत्तिरनुकार्यते। देहो रथस्त्विन्द्रियाश्वः संवत्सररयो गतिः द्विकर्मचक्रस्त्रिगुणध्वजः पञ्चासुबन्धुरः। मनोरश्मिर्बुद्धिसूतो हृन्नीडो द्वन्द्वकूबरः पञ्चेन्द्रियार्थप्रक्षेपः सप्तधातुवरूथकः। आकूतिर्विक्रमो बाह्यो मृगतृष्णां प्रधावति एकादशेन्द्रियचमूः पञ्चसूना विनोदकृत् संवत्सरश्चण्डवेगः कालो येनोपलक्षितः। तस्याहानिह गन्धर्वा गन्धर्व्यो रात्रयः स्मृताः हरन्त्यायुः परिक्रान्त्या षष्ट्युत्तरशतत्रयं कालकन्या जरा साक्षाल्लोकस्ताम्नाभिनन्दति। स्वसारं जगृहे मृत्युः क्षयाय यवनेश्वरः आधयो व्याधयस्तस्य सैनिका यवनाश्चराः। भूतोपसर्गाशुरयः प्रज्वारो द्विविधो ज्वरः एवं बहुविधैर्दुःखैर्दैवभूतात्मसम्भवैः क्लिश्यमानः शतं वर्षं देहे देही तमोवृतः। प्राणेन्द्रियमनोधर्मानात्मन्यध्यस्य निर्गुणः शेते कामलवान् ध्यायन् ममाहमिति कर्मकृत् यदात्मानमविज्ञाय भगवन्तं परं गुरुं। पुरुषस्तु विषज्येत गुणेषु प्रकृते स्वदृक् गुणाभिमानी सतदा कर्माणि कुरुते वशः। शुक्लं कृष्णं लोहितं वा यथा कर्माभिजायते शुक्लात् प्रकाशभूयिष्ठान् लोकानाप्नोति कर्हिचित्। दुःखोदर्कान् क्रियायासांस्तमः शोकोत्कटान् क्वचित् क्वचित् पुमान् क्वचिच्च स्त्री क्वचिन्नो भयमन्धधीः। देवो मनुष्यस्तिर्यग्वा यथा कर्मगुणं भवः क्षुत्परीतो यथा दीनः सारमेयो गृहं गृहं चरन् विन्दति यद्दिष्टं दण्डमोदनमेव वा। तथा कामाशयो जीव उच्चावचपथा भ्रमन् उपर्यधो वा मध्ये वा याति दिष्टं प्रिया प्रियं। दुःखेष्वेकतरेणापि दैवभूतात्महेतुषु जीवस्य न व्यवच्छेदः स्याच्चेत् तत्तत्प्रतिक्रिया। यथा हि पुरुषो भारं शिरसा गुरुमुद्वहन् तं स्कन्धेन स आधत्ते तथा सर्वाः प्रतिक्रियाः। नैकान्ततः प्रतीकारः कर्मणां कर्म केवलं द्वयं ह्यविद्योपसृतं स्वप्ने स्वप्न इवानघ।
अर्थे ह्यविद्यमानेऽपि संसृतिर्न निवर्तते मनसा लिङ्गरूपेण स्वप्ने विचरतो यथा अथात्मनोऽर्थभूतस्य यतो नर्थपरम्परा संसृतिस्तद्व्यवच्छेदो भक्त्या परमया गुरौ वासुदेवे भगवती भक्तियोगः समाहितः सध्रीचीनेन वैराग्यं ज्ञानं च जनयिष्यति सोचिरादेव राजर्षिः स्यादच्युतकथाश्रयः शृण्वतः श्रद्दधानस्य नित्यदा स्यादधीयतः यत्र भागवता राजन् साधवो विशदाशयाः भगवद्गुणानुकथनश्रवणव्यग्रचेतसः तस्मिन् महन्मुखरिता मधुभिच्चरित्र पीयूषशेषसरितः परितः स्रवन्ति ताये पिबन्त्यवितृषो नृपगाढकर्णैस्तान्न स्पृशन्त्यशनतृड्भयशोकमोहाः एतैरुपद्रुतो नित्यं जीवलोकस्वभावजैः न करोति हरिर्नूनं कथामृतनिधौ रतिं प्रजापतिपतिः साक्षात् भगवान् गिरिशो मनुः दक्षादयः प्रजाध्यक्षा नैष्ठिकाः सनकादयः मरीचिरत्र्यङ्गिरसौ पुलस्त्यः पुलहः क्रतुः भृगुर्वसिष्ठ इत्येते मदन्ता ब्रह्मवादिनः अद्यापि वाचस्पतयस्तपो विद्यासमाधिभिः पश्यन्तोऽपि न पश्यन्ति पश्यन्तं परमेश्वरम् शब्दब्रह्मणि दुष्पारे चरन्त उरुविस्तरे मन्त्रलिङ्गैर्व्यवच्छिन्नं भजन्तो न विदुः परं यदा यमनुगृह्णाति भगवानात्मभावितः स जहाति मतिं लोके वेदे च परिनिष्ठितां तस्मात् कर्मसु बर्हिष्मन्नग्नानादर्थकाशिषु मार्थदृष्टिं कृतः श्रोत्रस्पर्शि स्वस्पृष्टवस्तुषु स्वं लोकं न विदुस्ते वै यत्र देवो जनार्दनः आहुर्धूम्रधियो वेदं सकर्मकमतद्विदः आस्तीर्यदर्भैः प्रागग्रैः कार्त्स्नेन क्षितिमण्डलं स्तब्धो बृहद्वधान्मानी कर्मणा वैषि यत्परं तत्कर्म हरितोषं यत्सा विद्या तन्मतिर्यया हरिर्देहभृतामात्मा स्वयं प्रकृतिरीश्वरः तत्पादमूलं शरणं यतः क्षेमो नृणामिह स वै प्रियतमश्चात्मा यतो न भयमण्वपि इति वेद स वै विद्वान् यो विद्वान् स गुरुर्हरिः नारद उवाच प्रश्न एवं हि सञ्छिन्नो भवतः पुरुषर्षभ अत्र मे वदतो गुह्यं निशामय सुनिश्चितम् क्षुद्रञ्चरं सुमनसां शरणे मिथित्वा रक्तं षडङ्घ्रिगणसामसु लुब्धकर्णम् अग्रे वृकानसुतृपो विगणय्य यान्तं पृष्ठे मृगं मृगय लुब्धकबाणभिन्नम् अस्यार्थः सुमनः सधर्मणां स्त्रीणां शरण आश्रमे पुष्पमधुगन्धवत् क्षुद्रतमं काम्यकर्मविपाकजं कामसुखलवं जह्व्योपस्थ्यादिविचिन्वन्तं मिथुनीभूय तदभिनिवेशितमनसं षडङ्घ्रिगणसामगीत वदति मनोहर वनितादिजनालापे श्वतितरामतिप्रलोभितकर्णमग्रे वृकयूथवदात्मन आयुर्हरतो होरात्रान्तान् काललवविशेषानविगणय्य गृहेषु विहरन्तं पृष्ठत एव परोक्षमनुप्रवृत्तो लुब्धकः कृतान्तोऽन्तःशरेण यमिह पराविध्यति तमिममात्मानमहोराजन् भिन्नहृदयं द्रष्टुमर्हसीति सत्वं विचक्ष्य मृगचेष्टितमात्मनोऽन्तश्चित्तं नियच्छ हृदि कर्णधुनिं च चित्ते जह्यङ्गनाश्रममसत्तमयूथगाथं प्रीणीहि हंसशरणं विरमक्रमेण राजोवाच श्रुतमन्वीक्षितं ब्रह्मन् भगवान् यदभाषत नैतज्जानन्त्युपाध्यायाः किं न ब्रूयुर्विदुर्यदि संशयोऽत्र तु मे विप्र सञ्छिन्नस्तत्कृतो महान् ऋषयोऽपि हि मुह्यन्ति यत्र नेन्द्रियवृत्तयः कर्माण्यारभते येन पुमानिह विहायतम् अमुत्रान्येन देहेन जुष्टानि स यदश्नुते इति वेदविदां वादः श्रूयते तत्र तत्रः कर्म यत्क्रियते प्रोक्तं परोक्षं न प्रकाशते नारद उवाच येनैवारभते कर्म तेनैवामुत्र तत्पुमान् भुङ्क्ते ह्यव्यवधानेन लिङ्गेन मनसा स्वयं शयानमिममुत्सृज्य श्वसन्तं पुरुषो यथा कर्मात्मन्याहितं भुङ्क्ते तादृशेनेतरेण वा ममैते मनसा यद्यदसावहमिति ब्रुवन् गृह्णीयात् तत्पुमान् राद्धं कर्म येन पुनर्भवः यथानुमीयते चित्तमुभयैरिन्द्रियैहितैः एवं प्राग्देहजं कर्म लक्ष्यते चित्तवृत्तिभिः
नानुभूतं क्व चानेन देहेनादृष्टमश्रुतं कदाचिदुपलभ्येत यद्रूपं यादृगात्मनि तेनास्य तादृशं राजन् लिङ्गिनो देहसम्भवं श्रद्धत्स्वाननुभूतोऽर्थो न मनः स्प्रष्टुमर्हति मन एव मनुष्यस्य पूर्वरूपाणि शंसति भविष्यतश्च भद्रं ते तथैव न भविष्यतः अदृष्टमश्रुतं चात्र क्वचिन्मनसि दृश्यते यथा तथानुमन्तव्यं देशकालक्रियाश्रयं सर्वे क्रमानुरोधेन मनसीन्द्रियगोचराः आयान्ति वर्गशो यान्ति सर्वे समनसो जनाः सत्वैकनिष्ठे मनसि भगवत्पार्श्ववर्तिनि तमश्चन्द्रमसि वेदमुपरज्यावभासते नाहं ममेति भावोऽयं पुरुषे व्यवधीयते यावद्बुद्धिमनोक्षार्थगुणव्यूहो ह्यनादिमान् सुप्तिमूर्छोपतापेषु प्राणायनविघाततः नेहतेऽहमिति ज्ञानं मृत्युप्रज्वारयोरपि गर्भे बाल्येऽप्यपौष्कल्यादेकादशविधं तदा लिङ्गं न दृश्यते यूनः कुह्वां चन्द्रमसो यथा अर्थे ह्यविद्यमानेऽपि संसृतिर्न निवर्तते ध्यायतो विषयानस्य स्वप्ने नर्थागमो यथा एवं पञ्चविधं लिङ्गं त्रिवृत् षोडशविस्तृतम् एष चेतनया युक्तो जीव इत्यभिधीयते अनेन पुरुषो देहानुपादत्ते विमुञ्चति हर्षं शोकं भयं दुःखं सुखं चानेन विन्दति यथा तृणजलूकेयं नापयात्यपयाति च न त्यजेन्म्रियमाणोऽपि प्राग्देहाभिमतिं जनः यावदन्यं न विन्देत व्यवधानेन कर्मणां मन एव मनुष्येन्द्रभूतानां भवभावनं यदाक्षैश्चरितान् ध्यायन् कर्माण्याचिनुते सकृत् सति कर्मण्यविद्यायां बन्धः कर्मण्यनात्मनः अतस्तदपवादार्थं भज सर्वात्मना हरिं पश्यंस्तदात्मकं विश्वं स्थित्युत्पत्त्यप्ययायतः मैत्रेय उवाच भागवतमुख्यो भगवान् नारदो हंसयोर्गतिं प्रदर्श्य ह्यमुमामन्त्र्य सिद्धलोकं ततो गमत् प्राचीनबर्हिराजर्षिः प्रजासर्गाभिरक्षणे आदिश्य पुत्रानगमत्तपसे कपिलाश्रमं तत्रैकाग्रमना वीरो गोविन्दचरणाम्बुजं विमुक्तसङ्गोऽनुभजन् भक्त्या तत्साम्यतामगात् एतदध्यात्मपारोक्ष्यं गीतं देवर्षिणा नघ यः श्रावयेद्यः शृणुयात् सलिङ्गेन विमुच्यते एतन्मुकुन्द यशसा भुवनं पुनानं देवर्षिवर्यमुखनिःसृतमात्मशौचं यः कीर्त्यमानमधिगच्छति पारमेष्ठ्यं नास्मिन् भवे भ्रमति मुक्तसमस्तबन्धः अध्यात्मपारोक्ष्यमिदं मयाधिगतमद्भुतम् एवं स्त्रियाश्रमः पुंसश्छिन्नो मुत्र च संशयः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे विदुरमैत्रेयसंवादे प्राचीनबर्हिर्नारदसंवादो नाम 39 अध्यायः।